राम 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 सर्वेभ्यः स्वागतम। वेलकम टू लर्निंग टू चैंट श्रीमन्नारायणीयम क्लास 63। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। श्रीकान्तो मातुलो यस्य जननी सर्वमङ्गला जनकः शङ्करो देवः तं वन्दे कुञ्जराननं। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। We shall begin with revision of 34th first 5 shlokas. Revision, you can begin. Amogha Ramya, whoever is well. You can start the revision. अथ चतुस्त्रिंशत्तमं दशकम् गीर्वाणैरर्थ्यमानो दशमुखनिधनं कोसलेष्विष्य शृङ्गे पुत्रीजामिष्टिमिष्ट्वा ददुषि दशरथक्ष्माभृते पाजसाग्र्यम् तद्भुक्त्या तत्पुरीन्ध्रीष्वपि तिसृषु समं जातगर्भासु जातः तद्भुक्त्या तत्पुरन्ध्रीष्वपि तिसृषु समं जातगर्भासु जातः रामस्त्वं लक्ष्मणेन स्वयमथ भरतेनापि शत्रुघ्ननाम्ना कोदण्डी कौशिकस्य क्रतुवरमपि तुं लक्ष्मणेनानुजातः यातो भूस्तातवाचा मुनिकथितमनुद्वन्द्वशान्ताध्वखेदः नृणान्त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम् मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पथि पदरजसा प्राप्य वैदेहगेहम् भिन्दानश्चान्द्रचूडं धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठथास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः। Ramya. सुखमिह निवसन्तान्तया कान्तमूर्ते शत्रुघ्नैकदाभोगतपतिभजते मातुलस्याधिवासं तातामगद्धोऽभिषेकस्तव किल विहरन्त्येकयाधीशपुत्र्या तातोऽज्ञायतुकां वनमनुजवधू संयुतश्चापधारः पौराणारुध्यमार्गे गुहनिलयगतस्त्वं जटाचीरधारी रामसंकीर्य गङ्गाधिपदि पुनस्तं भरद्वाजमाला नत्वाहेतोरति सुखमभसश्चित्रकूटे गिरीन्द्रे। We'll go move on to new shloka. Arjun, repeat after me. Shloka 6. Shrutva putrarti khinnam khalu
भरतमुखात् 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 स्वर्गयातं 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 स्वतातं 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 तप्तः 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 दत्वाम्बु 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 तस्मै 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 निदधिथ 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 भरते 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 पादुकां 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 मेदिनीं च मीदि मी- मीदिनीं च मेदिनीं मीदिनीं च मे मीदिनीं ओ मेदिनीं च मेदिनीं च अत्रिं अत्रिम् अत्रिम् नत्वाथ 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 गत्वा वनं गत्वा वनं गत्वा वनम् अतिविपुलम् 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 दण्डकं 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 चण्डकायं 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 हत्वा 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 दैत्यं विराधं दैत्यं विराधं दैत्यं विराधं सुगतिं सुगतिं सुगतिम् अकलयः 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 चारुभोः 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 शारभङ्गीं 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 श्रुत्वा पुत्रार्ति श्रुत्वा पुत्रार्ति श्रुत्वा पुत्रार्ति खिन्नं खलु खिन्नं खलु खिन्नं खलु भरतमुखात् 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 स्वर्गयातं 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 स्वतातं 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 तप्तो दत्त्वा तप्तो दत्त्वा तप्तो दत्त्वा अम्बु तस्मै अम्बुतस्मै अम्बुतस्मै निदधिथ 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 भरते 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 पादुकां मेदिनीं च पादुकां मेदिनीं च पादुकां मेदिनीं च अत्रिन्नत्वा अत्रिं नत्वा अत्रिं नत्वा अथ गत्वा अथ गत्वा अथ गत्वा वनमतिविपुलं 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 दण्डकं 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 चण्डकायं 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 हत्वा दैत्यं हत्वा दैत्यं हत्वा दैत्यं विराधं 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 सुगतिमकलयः सुगतिमकलयः
सुगतिमकलयः चारुभोः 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 शारभङ्गीम् शारभङ्गीं शारभङ्गीं श्रुत्वा पुत्रार्तिखिन्नम् श्रुत्वा पुत्रार्तिखिन्नं श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् खलु भरतमुखात् खलु भरतमुखात् स्वर्गयातं स्वतातं स्वर्गयातं स्वतातं स्वर्गयातं स्वतातं श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं तप्तो दत्त्वाम्बुतस्मै तप्तो दत्त्वाम्बुतस्मै तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते निदधिथ भरते निदधिथ भरते पादुकां मेदिनीं च पादुकां मेदिनीं च पादुकां मेदिनीं च तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुकां मेदिनीं च तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुकां मेदिनीं च तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुकां मेदिनीं च अत्रिन्नत्वाथ गत्वा अत्रिं नत्वाथ गत्वा अत्रिं नत्वाथ गत्वा वनमतिविपुलम् वनमतिविपुलं दण्डकं चण्डकायम् दण्डकं चण्डकायम् दण्डकं चण्डकायम् अत्रिन्नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायम् अत्रिन्नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायम् अत्रिन्नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायम् हत्वा दैत्यं विराधम् हत्वा दैत्यं विराधम् हत्वा दैत्यं विराधम् सुगतिमकलयः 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 चारुभोः शारभङ्गीम् चारुभोः शारभङ्गीं चारुभोः शारभङ्गीम् हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोः शारभङ्गीम् हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोः शारभङ्गीम् हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोः शारभङ्गीम् Full stop. श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते
पादुकां मेदिनीं च अत्रिन्नत्वाथ गत्वा वनमतिविपुलं दण्डकञ्चण्डकायं हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोः शारभङ्गी. Good. Next. Shloka 7. Natva नत्वा नत्वा Agasthyam अगस्त्यम् अगस्त्यम् Samastashara समस्ताशर समस्ताशर Nikara निकर निकर Sapatra सपत्र सपत्र Akritim आकृतिम् आकृतिम् तापसेभ्यः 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 प्रत्यश्रौषीः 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 प्रियैषी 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 तदनु च तदनु च मुनिना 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 वैष्णवे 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 दिव्यचापे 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 ब्रह्मास्त्रे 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 चापि दत्ते चापि दत्ते चापि दत्ते पथि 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 पितृसुहृदम् पितृसुहृदं पितृसुहृदं वीक्ष्य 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 भूयः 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 जटायुं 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 मोदात् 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 गोदा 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 तटान्ते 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 परिरमसि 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 पुरा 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 पञ्चवट्यां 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 वधूट्या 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 नत्वागस्त्यं नत्वागस्त्यं समस्ताशर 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 निकरसपत्र निकर सपत्र आकृतिम् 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 तापसेभ्यः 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 प्रत्यश्रौषीः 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 प्रियैषी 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 तदनु च तदनु च मुनिना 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 वैष्णवे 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 दिव्यचापे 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 ब्रह्मास्त्रे ब्रह्मास्त्रे ब्रह्मास्त्रे
चापि दत्ते चापि दत्ते चापि दत्ते पथि पितृसुहृदम् पथि पितृसुहृदम् पथि पितृसुहृदम् वीक्ष्य भूयः वीक्ष्य भूयः वीक्ष्य भूयः जटायुम् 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 मोदात् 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 गोदातटान्ते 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 परिरमसि पुरा परिरमसि पुरा परिरमसि पुरा पञ्चवट्याम् पञ्चवट्यां पञ्चवट्यां वधूट्या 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 नत्वागस्त्यं समस्ता नत्वागस्त्यं समस्ता नत्वागस्त्यं समस्ता आशरनिकर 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 सपत्राकृतिं तापसेभ्यः सपत्राकृतिं तापसेभ्यः सपत्राकृतिं तापसेभ्यः समस्ताशरनिकर सपत्राकृतिम् समस्ताशरनिकर सपत्राकृतिं समस्ताशरनिकर सपत्राकृतिं तापसेभ्यः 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 नत्वागस्त्यं समस्ताशरनिकर सपत्राकृतिं तापसेभ्यः नत्वागस्त्यं समस्ताशरनिकर सपत्राकृतिं तापसेभ्यः नत्वागस्त्यं समस्ताशरनिकर सपत्राकृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषी प्रत्यश्रौषी प्रियैषी प्रत्यश्रौषी प्रियैषी तदनु च मुनिना तदनु च मुनिना तदनु च मुनिना वैष्णवे दिव्यचापे वैष्णवे दिव्यचापे वैष्णवे दिव्यचापे प्रत्यश्रौषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे प्रत्यश्रौषी प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे प्रत्यश्रौषी प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते ब्रह्मास्त्रे चापि दत्ते ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदम् पथि पितृसुहृदम् पथि पितृसुहृदम् वीक्ष्य भूयो जटायुम् वीक्ष्य भूयो जटायुम् वीक्ष्य भूयो जटायुम् ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदम् वीक्ष्य भूयो जटायुम् ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदम् वीक्ष्य भूयो जटायुम् ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदम् वीक्ष्य भूयो जटायुम् मोदाद् गोदातटान्ते मोदात् गोदातटान्ते मोदात् गोदातटान्ते परिरमसि पुरा परिरमसि पुरा
परिरमसि पुरा पञ्चवट्यां वधूट्या पञ्चवट्यां वधूट्या मोदाद्गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या मोदात् गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या मोदात् गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या नत्वागस्त्यं समस्ताशरणिकरसपत्राकृतिं तापसेभ्यः प्रत्यश्रौषि प्रियैषि तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुं मोदात् गोदातटां ते परिरमसि पुरा पञ्चवट्यां वधूट्या Okay, good. Now we'll go to shloka 8. Are you able to hear me now, Ramya? Yes, I'm able to hear you. Okay. प्राप्तायाः शूर्पणख्याः मदनचल धृतेः अर्थनैः निस्सहात्मा तां सौमित्रो विसृज्य प्रबलतमरुषा तेन निर्लून नासाम् दृष्ट्वैनाम् रुष्टचित्तम् खरम् अभिपतितम् दूषणं च त्रिमूर्धम्
व्याहिंसीः व्याहिंसीः आशरानपि आशरानपि अयुत अयुत समधिकान् समधिकान् तत्क्षणात् Sorry, I couldn't hear you. तत्क्षणात् अक्षतोष्मा Amogha, you take one round, then we'll see if Ramya's there is some connection. If you can hear me clearly, you take this round. Okay. Ramya can, you continue, Ramya. प्राप्तायाः शूर्पणख्याः मदनचलधृतेः अर्थनैः निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लून नासाम् दृष्ट्वैनाम् रुष्टचित्तम् खरम् अभिपतितम् दूषणञ्च त्रिमूर्धम् व्याहिंसीः आशरानपि अयुतसमधिकान् तत्क्षणात् अक्षतोष्मा प्राप्ताया शूर्पणख्याः मदनचलधृतेः
अर्थनैर्निस्सहात्मा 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 मदनचलधृतेरर्थनैर्निस्सहात्मा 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 प्राप्ताया शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा प्राप्ताय शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा प्राप्ताय शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य तां सौमित्रौ विसृज्य तां सौमित्रौ विसृज्य प्रबलतमरुषा प्रबलतमरुषा तेन निर्लूननासाम् तेन निर्लूननासा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासाम् तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासा दृष्ट्वैनां रुष्टचित्तम् दृष्ट्वैनां खरमभिपतितम् खरमभिपतितम् दूषणं च त्रिमूर्धम् दूषणं च त्रिमूर्धम् दृष्ट्वैनां रुष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम् दृष्ट्वैनां रुष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम् दृष्ट्वैनां रुष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम् व्याहिंसीराशरानपि व्याहिंसीराशरानपि अयुतसमधिकान् अयुतसमधिकान् तत्क्षणादक्षतोष्मा तत्क्षणादक्षतोष्मा व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणादक्षतोष्मा व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणादक्षतोष्मा व्याहिंसीराशरानप्ययुतसमधिकान् तत्क्षणादक्षतोष्मा प्राप्ताय शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासा दृष्ट्वैनां रुष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम्
व्याहिंसीरसरानप्ययुतसमधिकान् तत्क्षणादक्षतोष्मा व्याहिंसीरसरानप्ययुतसमधिकांस्तत्क्षणादक्षतोष्मा. Good. Shloka 9. Amogha. Sodarya. सोदर्या सोदर्या Proktavarta. प्रोक्तवार्ता प्रोक्तवार्ता Vivasha. विवश विवश Dashamukha. दशमुख दशमुख Adishta. आदिष्ट आदिष्ट Maricha. मारीच मारीच Maya Sarangam. माजासारङ्गम् माजासारङ्गम् Tarasakshyah. सारसाक्ष्याः सारसाक्ष्याः There's no visarga. It's just Sarasakshya. सारसाक्ष्या सारसाक्ष्या Sprihitamanu. Sprihitam. स्पृहितम् स्पृहितम् Anugataha. अनुगतः अनुगतः Pravadhihi. प्रावधीः प्रावधीः Banaghatam. बाणघातम् बाणघातम् Tanmaya. तन्माया तन्माया Akranda. आक्रन्द आक्रन्द Niryapita. निर्यापित निर्यापित Bhavadanujam. भवदनुजाम् भवदनुजाम् Ravanaha. रावणः रावणः Tam. ताम् ताम् Aharshit. अहर्षीत् अहर्षीत् Tenartaha. तेनार्तः तेनार्तः Apitvamantaha. अपि त्वमन्तः अपि त्वमन्तः Imapi. किमपि किमपि Mudam adhaha. मुदमधाः मुदमधाः Tadvadha. तद्वध तद्वध Upayalabhat. उपायलाभात् उपायलाभात् Sodarya. सोदर्या सोदर्या Proktavarta. प्रोक्तवार्ता प्रोक्तवार्ता Vivasha Dashamukha. विवशदशमुख विवशदशमुख Adishta Maricha. आदिष्टमारीच आदिष्टमारीच Maya Sarangam. माजासारङ्गम् माजासारङ्गम् Tarasaksya. सारसाक्ष्या सारसाक्ष्या
सारसाक्ष्या स्पृहितं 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 अनुगतः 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 स्पृहितमनुगतः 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 प्रावधीः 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 बाणघातम् बाणघातं बाणघातं तन्मायाक्रन्द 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 निर्यापित नित्यापित नित्यापित भवदनुजाम् भवदनुजां भवदनुजां रावणः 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 तामहर्षीत् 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 तेनार्तोऽपि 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 त्वमन्तः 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 किमपि मुदमधाः किमपि मुदमधाः किमपि मुदमधाः तद्वध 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 उपायलाभात् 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 सोदर्या प्रोक्तवार्ता सोदर्या प्रोक्तवार्ता सोदर्या प्रोक्तवार्ता विवशदशमुख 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 आदिष्टमारीच आदिष्टमारीच आदिष्टमारी मायासारङ्गम् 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 प्रोक्तवार्ता विवशदशमुखादिष्टमारीच मायासारङ्गम् प्रोक्तवार्ता विवशदशमुखादिष्टमारीच मायासारङ्गम् प्रोक्तवार्ता विवशदशमुखादिष्टमारीच मायासारङ्गम् तारसाक्ष्या स्पृहितम् सारसाक्ष्या स्पृहितम् सारसाक्ष्या स्पृहितम् अनुगतः प्रावधीर्बाणघातम् अनुगतः प्रावधीर्बाणघातम् अनुगतः प्रावधीर्बाणघातम् सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीच मायासारङ्गम् सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीच
दृष्टमारीचमाजासारङ्गं सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् सोदत्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीचमाजासारङ्गं सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् तन्मायाक्रन्द तन्मायाक्रन्द निर्यापितभवदनुजाम् निर्यापितभवदनुजाम् रावणस्तामहर्षीत् रावणस्तामहर्षीत् तन्मायाक्रन्द निर्यापितभवदनुजाम् रावणस्तामहर्षीत् तन्मायाक्रन्द निर्यापितभवदनुजां रावणस्तामहर्षीत् तन्मायाक्रन्द निर्यापितभवदनुजां रावणस्तामहर्षीत् तेनार्तोऽपि त्वमन्तः तेनार्तोऽपि त्वमन्तः किमपि मुदमधाः तद्वधोपायलाभात् तेनार्तोऽपि त्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात् तेनार्तोऽपि त्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात् तेनार्तोऽपि त्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात् सोदत्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीचमाजासारङ्गं सारसाक्ष्या स्पृहितमनुगता प्रावधीर्बाणघातम् तन्मायाक्रन्द निर्यापितभवदनुजां रावणस्तामहर्षीत् तेनार्तोऽपि त्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात् गुड श्लोका 10 अर्जुन अर्जुन Arjuna. Okay, Amogha, you continue. Oh, Arjun is also here. Okay, Arjun, you recite. I can hear you. Bhuyaha. Bhuyaha. No, can't hear you. I can see you. See your lips moving. I can't hear you. Okay, Bhuyaha. Bhuyaha. Tanvim. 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 Vichinvan. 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 Ahrita. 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 Dashamukhaha. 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 Tvadvadhum. Tvadvadhum. Tvadvadhum.
मद्वधेन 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 इत्युक्त्वा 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 याते जटायौ याते जटायौ याते जटायौ दिवमथ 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 सुहृदः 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 प्रातनोः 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 प्रेतकार्यम् प्रेतकार्यं प्रेतकार्यं गृह्णानम् गृह्णानं गृह्णानं तं कबन्धम् तं कबन्धं तं कबन्धं जघनिथ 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 शबरीं प्रेक्ष्य शबरीं प्रेक्ष्य शबरीं प्रेक्ष्य पम्पातटे त्वं पम्पातटे त्वं पम्पातटे त्वं सम्प्राप्तः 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 वातसूनुम् वातसूनुं वातसूनुं भृशमुदितमनाः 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 पाहि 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 वातालयेश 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 भूयस्तन्वीम् भूयस्तन्वीं भूयस्तन्वीं विचिन्वन् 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 आहृतदशमुखः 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 त्वद्वधूम् त्वद्वधूं त्वद्वधूं मद्वधेनेति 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 उक्त्वा याते उक्त्वा याते उक्त्वा याते जटायौ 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 दिवमथ सुहृदः दिवमथ सुहृदः दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् प्रातनोः प्रेतकार्यं प्रातनोः प्रेतकार्यं गृह्णानन्तं कबन्धम् गृह्णानन्तं कबन्धं गृह्णानन्तं कबन्धं. That is not wrong. Say, but we will stick to grinha. Tell the na first and then the ha. Grinhanantam kabandham. गृह्णानन्तं कबन्धं गृह्णानन्तं कबन्धं Jaghanitha shabarim. जघनिथ शबरीं जघनिथ शबरीं Prekshya pampatate tvam. प्रेक्ष्य पम्पातटे त्वं प्रेक्ष्य पम्पातटे त्वं Samprapto vatasunum. सम्प्राप्तो वातसूनुं सम्प्राप्तो वातसूनुं Bhrishamudita manaha. Arjun. Bhrishamudita manaha. भृशमुदितमनाः
भृशमुदितमनाः पाहि वातालयेश पाहि वातालयेश पाहि वातालयेश भूयस्तन्वीं विचिन्वन्नहृत भूयस्तन्वीं विचिन्वन्नहृत भूयस्तन्वीं विचिन्वन्नहृत दशमुखस्त्वद्वधूम् दशमुखस्त्वद्वधूं दशमुखस्त्वद्वधूं मद्वधेनेत्युक्त्वा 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 याते जटायौ दिवमथ याते जटायौ दिवमथ याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् सुहृदः प्रातनोः प्रेतकार्यम् सुहृदः प्रातनोः प्रेतकार्यम् भूयस्तन्वीं विचिन्वन्नहृत दशमुखस्त्वद्वधूम् मद्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् भूयस्तन्वीं विचिन्वन्नहृतदशमुखस्त्वद्वधूं मद्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् भूयस्तन्वीं विचिन्वन्नहृतदशमुखस्त्वद्वधूं मद्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् गृह्णानन्तं कबन्धम् गृह्णानन्तं कबन्धम् गृह्णानन्तं कबन्धम् जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वम् जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं गृह्णानन्तं कबन्धं जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वम् गृह्णानन्तं कबन्धं जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं गृह्णानन्तं कबन्धं जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुम् सम्प्राप्तो वातसूनुं भृशमुदितमनाः पाहि भृशमुदितमनाः पाहि भृशमुदितमनाः पाहि वातालयेश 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 सम्प्राप्तो वातसूनुम् भृशमुदितमनाः पाहि वातालयेश सम्प्राप्तो वातसूनुं भृशमुदितमनाः पाहि वातालयेश सम्प्राप्तो वातसूनुं भृशमुदितमनाः पाहि वातालयेश भूयस्तन्वीं विचिन्वन्नहृतदशमुखस्त्वद्वधूं मद्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् गृह्णानन्तं कबन्धं जघनिथ गृह्णानन्तं कबन्धं
जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनाः पाहि वातालयेश. Very good. I only will tell the next this thing twice. I will only tell at the end. Iti Sriman-Narayaniye Shri Ramavataran Nama Chatustrimshatitamam Dashakam Samaptam. Iti Sriman-Narayaniye Shri Ramavataran Nama Chatustrimshatitamam Dashakam Samaptam. Narayanakhila Guro Bhagavan Namaste. There is also, you can also say Chatustrimshattamam. I think both are fine, I think. Anyway, we'll just go to a couple of announcements and then I will tell the whole Dashakam again for recording. And then we will take questions and hopefully some student recitations also for the first 5 shlokas. Memorization test, I have sent out the mails just before the class. You all should have received the memorization test link. If not, Amogha, are you here? If not, you can just post that form link. You would have received the mail, hopefully. You can copy paste that link on the chat. So memorization test, you can fill up the form and then as usual, I will send an Excel sheet for slots. We might start this Tuesday or Wednesday and hoping the first 26 to 30 Dashakams, not 31 to not beyond 30, 26 to 30, starting from Gajendra Moksha till the end of Amrita Mathanam. Then we shall have discourse starting from Dashakam 26 tomorrow. I just said from 26 because I don't know whether I will reach 30 or I will stop somewhere in between and then take it from there again. So I will begin with Dashakam 26 and however far it goes, we will have it tomorrow, Sunday evening 6:30 p.m. as usual. We will have 1.5 hours up to maximum 2 hours discourse depending on the time it takes. Yeah, as usual, it will be on YouTube. You know the channel, the recording. I will send out a mail anyway tomorrow morning or afternoon with the link and I'll post on the Telegram group also. These are 2 announcements, memorization test and discourse. Now I will repeat the whole Dashakam and then you can ask questions. Atha Chatustrimshattamam Dashakam Girvanirarthyamano Dashamukha Nidhanam Kosaleshvrishya Shringe Putriyamishtimishtva Dadushi Dasharathaksma Bhrite Payasagrim Tadbhuktya Tatpurandhrishvapiti Srishu Samanjata Garbha Sujataha Ramastvan Lakshmanena Swayamatha Bharatena Shatrughna Namna Kodandi Kaushikasya Kratuvaramavitul Lakshmanenanuyataha Yato Bhustatawacha Munikathitamανudvandvasham tadvakhedaha Nrânantrânaya bânirmunivacanabalat-tāṭakam pāṭayitva labdhvasmadastrajalam munivanamagamo devasiddhashramakhyam Marichandravayitva makhashirasi sharairanyarakṣamsi nighnan kalyang kurvanna Kalyam pathipadarajasa prapya vaidehageham Bhindanaschandrachudam dhanuravanisutamindirameva labdhva Rajyam pratishtathastvam tribhirapi cha samam bhratruviraih sadaraihi Arundhane rushandhe bhrugukulatилake sankramayyasvate jaha Yate yatosya yodhyam sukhamiha nivasan kantaya kantamurte Shatrughne kadatho gatavati bharate matulasya-dhivasam Tatarabdhobhishekastava kila vihatah kekayadhisha putrya Tatokta
यातु कामो वनमनुजवधू संयुतश्चापधारः पौरानारुध्य मार्गे गुहनिलयगतस्त्वं जटाचीरधारी नावासन्तीर्य गङ्गामधिपदविपुनस्तं भरद्वाजमारात् नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं तप्तो दत्वाम्बुतस्मै निददिथ भरते पादुकां मेदिनीं च अत्रिन्नत्वाथ गत्वा वनमति विपुलं दण्डकं चण्डकायं हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोः शारभङ्गीं नत्वागस्त्यं समस्ताशरनिकरसपत्राकृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुं मोदाद्गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्याम् प्राप्ताया शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासां दृष्ट्वैनां रुष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धं व्याहिंसीराशरानप्ययुत समधिकांस्तत्क्षणादक्षतोष्मा सोदर्या प्रोक्तवार्ता विवश दशमुखादिष्टमारीचमाया सारङ्गं सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् तन्मायाक्रन्द निर्यापितभवदनुजां रावणस्तामहार्षीत् तेनार्तोऽपि त्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात् भूयस्तन्वीं विचिन्वन्नहृतदशमुखस्त्वद्वधूं मद्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यं गृह्णानन्तं कबन्धं जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनाः पाहि वातालयेश इति श्रीमन्नारायणीये श्रीरामावतारं नाम चतुस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते. We shall keep it as चतुस्त्रिंशत् दशकम only, not चतुस्त्रिंशति. चतुस्त्रिंशत् is the correct form. So that is that. Any questions you can raise your hands and ask. I shall see if there are any questions here. Okay, many people have said regarding the memorization test you have not received. I will just see. I think I forgot to press the send button at the end. I will just check it out. 1 second. Yes. I just forgot to send it. You will receive it in a minute or two. I finished the whole process and forgot to send. No problem. You will receive the mails in a minute or two. You can register for the memorization test. Any other questions you have regarding anything else? You can raise your hands. Sundaravalli Shankar, then Jyoti Shanai. Ram Ram Guruji. First of all, congratulations. It feels very nice to see Janani also as a panelist.
Thank you. And I have heard in Upanyasams and all that when somebody is pregnant, if they listen to Bhagavatam, the child will be golden. So I can only imagine what your child is going to be. So I just want to pray and pray to God to give you all success. Thank you. Thank you. Thanks a lot. It's all the grace of Guru Vairappa. Jyoti Shanai. Yeah, Then Ram two. Ram. Yeah, the last part which you said is Chatushtrim Shatitam. Chatus is one word and Trim Shatitam is one word. No? Chatustrim. No, Chatustrimshat is one word. Chatustrimshat means 34. Chatustrimshat. Then what happens to the Atitam? I mean, how do you split that? Chatustrimshat tamam. Chatustrimshat tamam. That tamam is a pratyaya which tells like ST or TH in English. First, second, third, fourth, when we say that TH that we have there, it is that kind of a pratyaya. Tamam. Oh, okay. Thank you. Dhanyavad. Geetu 14384 and then Manamala. Ram. Ram Guruji. Congratulations. First, the last stanza, third line, first word, you pronounced it different today, right? That Grinhanam, you said, instead of Grishnanam. Is there any difference if we pronounce it that way? Does the meaning change? A meaning does not change. There is no problem. But traditionally, we always pronounce these na, ma, the two nas, na, and ma. When it comes along with ha like this, we pronounce it the other way, like Brahma, Grihnati or Grinhati, Vanhihi. All these we pronounce it this way. This is how the traditional Vedic pronunciation is. So we will stick to that. Okay. So when it is with ha, we have to tell the smaller one first and then the ha. Like that. Correct. Only these three letters, na, and ma. Okay. Yeah. Okay. Thank you, Guru. Dhanyavad. Vanamala, then Prabhakara Rao. Oh, sorry, Vanamala. Yes. Ram, I have just two doubts. One is in sloka number 6, fifth line. Is it Atrim or Atrim? My book says Atrim. Ikara is Hraswa, no doubt. Okay. Then the other one is in sloka number 8, first line. Praptayaha Shurpanakhya or Shurpanakhya? Shurpanakhya. Shurpanakhi only is her name. Shurpanakha is the name. So it is Shurpanakha. So it's only Shurpanakhya, not Shurpanakhya. Yes. Okay, thank you so much. Ram. Prabhakara Rao, then Kalyana Krishna. Prabhakara Rao. You can unmute yourself. Prabhakara. Namaste, sir. Namaste. I can hear you. Sir. I'm recently joined, sir. No problem. Yes, tell me. It's very fine, sir. Okay, good. Shubham. Namaste, sir. Namaste. Krishnan sir, namaste. Hello, good morning to you all. Namaste. Again, congratulations to you for your new life beginning the last month or so. Yes. My question is very simple. On Shloka 8, last line, I tried to break it up. Ayuta Sama Adhikan. Doesn't that become Ayuta Samadhikan? I think you're pronouncing it is not Sama Adhikan. It is Sam Adhikan. Sam is the Upasarga there for the word. I see. Yeah. So it is Ayuta Samadhikan. Yes, Ayuta Samadhikan. Okay, appreciate that. Thank you. Have a wonderful day. Thank you. Thanks a lot. Bye-bye. Jayalakshmi Ganeshan, then Amritavalli Sampath. Namaskaram ji. Namaste. It is regarding uploading of these two texts, 4 and 5. It is not. Yes.
Oh. Yeah, we have not uploaded the memorization tests since I know you have sent me a mail also. I saw that mail. I will tell the volunteers to upload it. Many people did not ask for it, so we just thought, should we upload or not? Should we put so many videos on YouTube? Anyway, I will tell the volunteers. Okay. Okay. Thank you, Ji. Thank you so much. Namaskar. Amritavalli Sampath, then Shanchan. Namaskaram, Guruji. Namaste. Congratulations. Thank you. நான் உங்க கல்யாணத்துக்கு கொடுக்கணும் நான் இதுவா இருக்கு. அது எப்படி நான் அதை ரீச் பண்ண வைக்கிறது உங்களுக்கு? நீங்க மெயில் அனுப்புங்க, இந்த கீழ ஐடிக்கு மெயில் அனுப்புங்க, நான் அப்புறம் சொல்றேன். இல்லன்னா நீங்க டைரக்டா யோகாக்கு டொனேஷன் கொடுத்துடலாம். இல்லன்னா நீங்க பர்சனலா கொடுத்துதான் நினைச்சேன்னா மெயில் அனுப்புங்க, நான் சொல்றேன். எனக்கு பிரசிடென்ட் ஏதாவது கிஃப்ட் கொடுக்கணும் நான் கல்யாணத்துக்கு, நான் மிஸ் பண்ணிட்டேன். அதான் அவசியம் நீங்க மெயில் அனுப்புங்க. கீழே இந்த மெயில் rama.vyoma@gmail.com அனுப்பிச்சிருக்கோம் இல்லையா, அதுக்கு நீங்க மெயில் அனுப்புங்க, நான் ரிப்ளை பண்றேன். இதோ ஒரு நிமிஷம் குருஜி. நமஸ்தே. யூபிஐ ஐடி மாதிரி இருக்கா, கூகுள் பே இது மாதிரி இருந்தா அந்த அமௌண்ட் நீங்க மெயில் அனுப்புங்க, நான் அதுக்கு ரிப்ளை பண்றேன். இங்க கிளாஸ்ல சொல்ல வேண்டாம், நான் மெயில்ல ரிப்ளை பண்றேன். ஓகே, தேங்க் யூ. धन्यवाद. हेलो. नमस्कार गुरुजी. நமஸ்காரம் குருஜி. சாந்தி பேசுறேன். நமஸ்காரம். ரொம்ப ரொம்ப சந்தோஷம். your classes are awesome. என்ன சொல்றதுன்னு தெரியல. இப்பதான் நான் ரெஜிஸ்டர் பண்ணிட்டேன். will I be eligible for the memorization test? எனக்கு எடுத்துக்கணும்னா நான் eligible. You can memorize from 26 to 30 now you are eligible. இல்லன்னா இப்ப உடனே 26 to 30 இந்த 5 பண்ண முடியலன்னா அடுத்த வாட்டி 31ல 35 இருக்கும். அப்புறம் பின்னாடி இருக்கிறதெல்லாம் மேக்கப் பண்ணிக்கலாம். நான் ட்ரை பண்ணலாம்னு பாக்குறேன். என்ன சரியா இந்த சாக்கு தான் நம்ம மெமரைஸ் பண்ணுவோம். என்ன that is correct. So there is no bar for memorization test at all. Anybody can join. If you can memorize, you can join. Okay. Namaskaram Guruji. Thank you. Dhanyawad. Dhanyawad. I think that is the end of all questions. I am putting everyone's hands. Everyone's hands down. I have put. Now you can raise your hands for recitation. The first 5 shlokas we can have some recitation. Only recitation. Yuvedha, we will start with you. Shloka number 1, 34.1. Once you finish recitation, please mute yourselves. Yuveda, you can start. Okay, I have muted you. Sorry, I had muted you. You can unmute yourself. Ram Mahodaya. Ram. I start? Yes. गीर्वाणैरर्थ्यमाणो दशमुखनिधनं कोसलेष्वृष्य शृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरथक्ष्माभृते पायसाग्र्यं तद्भुक्त्या तत्पुरन्ध्रीष्वपि तिसृषु समं जातगर्भासु जातः रामस्त्वं लक्ष्मणेन स्वयमथ भरतेनापि शत्रुघ्ननाम्ना. Good recitation. That tisrishu should not stress on the sakara. It's not tisrishu. Tisrishu. Okay. That's just be sri. Tisri. That's all. Tisrishu. Tisri. Thank you. Ram. Sundaravalli Shankar, then Shyamala Ramachandra. Shall I start? Okay, you can start. Shloka 2. कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातः यातो भूस्तातवाचा मुनिकथितमनुद्वन्द्वशान्ताद्वखेदः नृणां त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वा स्माधस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम्. You have to improve on the Mahapranas. Most of the Mahapranas were missed. Everywhere that Mahaprana should become a Mahaprana. Otherwise, good.
Next, okay, somebody has said they is not here. Maragadam, then Jyotishane. Maragadam Shloka 3. Maragadam Shloka 3. Vanakkam Guruji. Vanakkam. Shalom. Marisam travayitva makasirasi sarairanjya rakshamsi nikhnan kalyam kurvanna kalyam hadipadarajasa prapya vaideha keham bhindrasudam thanuravanisu taminti rame valapva Rajyam pradisthadastvam Virabhisatamam Khatruvirai Tadaraihi. It last line number so Pratishtha. Pratishtha. Mahaprana area improve ayirukku innu konjam effort. Thank you. Good. Thank you, sir. Thank you. Ram Ram Guruji. Ram Ram. You can hear me, right? Yes, I can. Arundhane Rushanthe Bhrugakullatilake Sankramayasvate Jaha Yate Yatosya Yodhya Sukhamiha Nivasan Kantaya Kantamurte Shatrughne Naikadatho Gatavati Bharate Matulasyaadhivastam Tatarabdhobhishek Tava kila vihatak Kekayadhisha putrya. There was a lot of disturbance actually. The background, there was a lot of disturbance. No problem. I could hear very well. Okay. Thank you. Ram Guruji, shall I go next? Yes. Tatoktya yatu kamo vanam anujavadu samyuktaschapadaaraha Pauranarudhya marge guhanilaya gataha tvam jatachiradari navasantirya gangam adipadavipunas Bharadwajamarat Natva Tadvakya Hetoho Atisukhamavasah Chitrakute Girindre. Good. Your fluency is good, but still Mahapranas, even though you are missing out. Most of the Mahapranas were not heard as Mahapranas. There's that specific special stress for that Mahaprana. Everywhere it was missed. Across the shloka it was missed. Okay, thank you Guruji, sorry about that. No problem. Jai Lakshmi Ganeshan Shloka 1 again. Then Asha Vishwanath Shloka 2. 1 second. Jai Lakshmi Ganeshan. Jai Lakshmi Ganeshan, yes. You are self-muted. After her, Asha Vishwanath. I'm not audible. Now you are audible. Yes. Dashamukha nidhanam kosaleshvasya shringe putriya mishtimishtva dadushi dasharathaksma bhrute payasagryam tadbhuktya tatpuram vrishvapi siddhishushu samam jatasya bhagujatah ramastvam lakshmanena swayamata bharatenapi Shatrughna namna. Thank you. Shatrughna and the Ghakara mattum varla verella undu. Asha Vishwanath Shloka 2. Ram Guruji. Ram. Congratulations for your marriage. Thank you. Kodandi Kaushikasya Kratuvaram avitum Lakshmanena nuyataha Yato bhustvat vacha muni kathitam anudvanda
चान्ताध्वखेदः नॄणान्त्राणाय बाणेरमुनिवचन बलात् ताटकान् पाटयित्वा लब्ध्वा स्मादस्त्रजालम् मुनिवनमगमो देव सिद्धाश्रमाख्यम्. Very good, very good. Good. You improved a lot. Thank you, Guruji. Bahut uttam prayas. Shanchan and then Panchanadam Swaminathan. Shanchan Shloka 3. मारीचं द्रावयित्वा मखशिरसि शैररण्ये रक्षांसि निघ्नन् कल्यां कुर्वन्नहल्या पतिपतरजसा प्राप्य वैदेहगेहम् बिन्दानान्द्रचान्द्रचूडं धनुरवनि सुतामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठतास्त्वं पिबीरपि च सम्प्रातृवीरैः सदारैः. Only the third line beginning, it didn't go very well. Bhindanas Chandrachudam. Listen to that properly again. Bindanas Chandrachudam. Bindana. Sorry. Bhindanas Chandrachudam. Bindanas Chandrachudam. Bindanas Chandrachudam. Bindanas Chandrachudam. Swaminathan sir, Shloka 4. Shloka 4. Can you hear me? Yes, very well. Okay. Arundhane Rushandhe Rugukula Tilake Sankramayasvathejaha Yate Yatosya Yodhyam Sukhamigane Vasankantayam Antamurte Shatrugnainaikadhato Ghatavati Bharate Matulakshyadivasam Natharabdhopishekas Avakila Dekataha Ekayadisha Putya. Very good, very good. Okay. Sounds very well. This meter also fits very well with the story that goes with it. Yes, yes. No, that's why he has chosen it. And for all long stories and long, this meter fits very well. That's why even the last 10 dashakams are also in this meter only. It's a very nice meter. Yeah, I'm very grateful you are teaching this because otherwise you don't get to learn this. I want myself to that we are all learning this together. Shubhamastu Agrima Saptahante Shanivasare Drakshyamaha. Tomorrow we will have the discourse at 6:30 p.m. Shubham. Ram.